ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्।
ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ
महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ
महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्।
ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्। ॐ महालक्ष्मे च विद्महे उल्लूरूपाय धीमहि तन्नो धन्दाः प्रचोदयात्।